श्रीमान् वेङ्कटनाथार्य कवितार्किकेसरे वेदान्ताचार्यवर्यो मे सन्ति दत्ताम् सता कृते प्रपत्ते तम् क्रेम् प्रायः श्रीनिवास अनुकम्पय इक्षुसारस्रवन्त्या इवयन्मूर्तया सर्खरायितम् समस्तजनने वन्दे सैतन्यस्तनयधायिने श्रेयसीम् श्रीनिवासस्य करुणामिव रूपिणीम् अभिनिकलोकः सुचरितमुष्टिन्तय दुरित मूर्छनाजुष्टम् सञ्चीवयतु दये माम् अञ्चन भवते पवविधरणतक्षम् पक्षपाद अनपिञ्छम् प्रगुणम् अनुविधेयम् प्राप्य पद्मासहायम् महति गुणः समाजे मानः पूर्वम् दयेत्वम् प्रतिवदसि यदार्हम् पाप्मानाम् मामकानाम् अनुभवितुम् अकम् ओक न अलम् आगामि कालः प्रचमयितुम् अक्षेषम् निष्कर्याभिनक् शक्यम् स्वयम् इदीहे दयेत्वम् सुविकृत श्रीनिवास शीतलित श्रेयसे जायसे नः अवतरणविशेषै आत्मलीलावदेशे अवमतिम् अनुकम्बे मन्दसिद्धेषु विद्धन् वृषभचिखरि नादत्वत् निदेशननूनम् बदयितापबाजाम् पाविन जन्म मृतु दये मृतितकामाहिते महिते धृतविभूति विवेशो विदत आत्मा दुरे मधुरे भृषगरिः सार्वभौमदयिते महिते महतिम् बहुकनिते निदेहे पलमूलहारम् लहरे कामम् सन्तुमिदः करम्बितगुण अवत्यानि पत्यानिनः कस्य अस्मिन् सदके सत् अम्बुकदके दोषस्रुतिम् शाम्यते निष्प्रत्योगवृषात्रे निर्जर जरत्कारज चलेन उच्चलन् दीन आलम्पन दया कल्लोल कोलाहल जयति यतिराजसूक्ते जयति मुकुन्दस्य पादुकायुगले दयवयदना त्रिवेतिम् अव्यन्नयन्त जयन्ते भुवि सन्तः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तकुरवे नमः